वंदिता किं करोति भो? किं कार्यं करोति? एतत् कार्यं कथम्? एवम् एवं जलं नास्ति कथं कार्यं करोति? जलम् आनयतु, उद्घाटयतु, नलिकाम् उद्घाटयतु। हाँ, किं सर्वत्र जलं ददातु। उत्तमम्। भवती प्रतिदिनं स्वच्छतां करोतु। हाँ किम् आम् अभवत् अभवत् तत् स्वच्छम् अभवत्। आगच्छतु आगच्छतु। किं किम् उपरि उच्चैः वदतु। हाँ उपरि अपि करोति। समाप्तं भो, बहु कार्यं न करोतु।